मिव प्रकटम् दधानो माणिक्यकुण्डलरुचिम् ममताभिधी श्रुत्यन्तसीमनिरतः सुतराम् च कामाक्षी तावककटाक्षयती स्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानताम् कुवलयम् प्रकटीकरोति नैमैत्तिको जलथमे च किमा कामाक्षी शून्यमुपमानम् अपाङ्गलक्ष्म्या श्रृङ्गादविभ्रमवती सुतरां स लज्जा नासाग्र कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षी चुम्बती दिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षी तुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च ओष्ठप्रभापटलविद्रुममुद्रिते ते वीचि सुभगे मुखकान्तिसिन्धौ कामाक्षी वारिभरपूरणलम्बमाना कालाम्बुवाहसरणिं लभते कटाक्षः का मन्दस्मितेर्धवलिता मणिकुण्डलां सुसम्पर्कलोहितरुचिः त्वदपाङ्गधारा कामाक्षी मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षी शीतलकृपारसनिर्जराम्भः सम्पर्कपक्ष्मणरुचिः त्वदपाङ्गमाला गोभिः सदा पुररिपोरभिलक्ष्यमाणा दूर्वा का कृत्पङ्कजं मम विकासयतु प्रमुष्णन् उल्लासमुत्पलरुचे स्तमसा निरोधा दोषानुषङ्गजडतां जगतां धुना कामाक्षी वीक्षणविलासदिनोदयस्तेः चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षी तावककटाक्षतमः का प्ररोहः प्रत्यन्मुखन्तु तु नयनं स्थिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रम् कामाक्षी वीक्षणरुचायुधि निर्जितन्ते नीलोत्पलं निरवशेषगताभिमानम् आगत्य तत्परिसरं श्रवणावतं सव्याजेन नूनमभयाद्धनमातनोति आश्चर्यमम्बमदनाभ्युदयावलम्बं कामाक्षी चञ्चलनिरीक्षणविभ्रमस्ते धैर्यं विदूयतनुते हृदि रागबन्धम् शम्भोस्तदेव विपरीततया मुनीना जन्तो सकृत्प्रणमतो जगदीर्यतां च तेजस्विताञ्च निशितां च मतिं सभाया कामाक्षी माक्षिकझरीमिव वैखरीम् च लक्ष्मीञ्च पतिपक्ष्मलयति क्षणवीक्षणन्ते कादम्बिनी किमयतेन जलानुषङ्गम् भृङ्गावली कुरुतेन पद्मम् किं वा कलिन्दतनया सह तेन गङ्गम् कामाक्षी निश्चयपदं नावताक्षिलक्ष्मीः काकोलपावकतृणीकरणेऽपि दक्षं कामाक्षी बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतन्ते चितं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवर्धितमम्बमोहकन्दोद्गतं भवमयं विषपादपं मे तुङ्गं चिनत्तु तु हि भवत्याः काञ्चीपुरेश्वरी कटाक्षकुठारधारा कामाक्षी घोरभवरोगचिकित्सनार्धम् अभ्यर्ध्यदेशिककटाक्ष विषप्रसादात् तत्रापि देवि लभते सुकृती कदाचित् अन्यस्य दुर्लभम् अपाङ्गमहौषधन्ते कामाक्षी देसिककृपाङ्कुरमाश्रयन्तो नाना तपो नियमनासितपासबन्धाः वासालयम् तव कटाक्षममुम् महातो लब्ध्वा सुखम् समधियो विचरन्ति लोके सापूतसंलपितसम्भृतमुग्धहासं व्रीडानुरागसहचारि विलोकनन्ते कामाक्षी कामपरिपन्थिनी मारवीरसाम्राज्यविभ्रमदशाम् सफलीकरोति कामाक्षी विभ्रम बलैकनिधिर्विधाय ब्रूवल्लि चापकुटिलीकृतिमेव चित्रम् स्वाधीनताम् तव निन्यायशशाङ्कमौळेः अङ्गार्थराज्यसुखलाभम् अपाङ्गवीरः कामाङ्कुरैकनिलयस्तव का दृष्टिपातः कामाक्षी भक्तमनसां प्रददातु कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनिना कालाम्बुवाहनिवहैः कलहाय ते ते कामाक्षी कालिममदेन सदा कटाक्षः का चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षी मन्मदरि पुंप्रतिमारताप मोहान्धकारजलदागमनेन नृत्यन् दुष्कर्म कबलीकरोतु मिश्रमे च करुचिस्त्वदपाङ्गकेकी कामाक्षी मन्मधरिपोरवलोकनेषु कान्तम् पयोजमिवत् तावकमक्षिपातम् प्रेमागमो दिवसवद्विकचीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति मूको विरञ्चति परं पुरुषः कुरूपः कन्दर्पतित्रिदशराजति किम् पचानः कामाक्षी केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरु नीलालका क्षणन्ते लीलालकामधुकरन्ति मनोज्ञना सा कारुण्यमम्ब मकरन्दति कामकोटी मन्ये ततः कमलमेव विलोचनन्ते आकाङ्क्षमाणफलदानविचक्षणायाः कामाक्षी तावककटाक्षककामधेनोः सम्पर्क एव कथमम्ब स्फुटं तनुकृतः पः सुतां संसारघर्मपरितापजुषां नराणाम् कामाक्षी शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ती मुक्ता गुणन्ती हिमवारिनिषेचनन्ती प्रेमाम्बुरासि सततस्नपितानि चित्रम् कामाक्षीः तावककटाक्षनिरीक्षणानि सन्धुक्षयन्ति मुहुरिन्धनराशिरीत्या मारद्रुहो मनसि मन्मदचित्रभानुम् कालाञ्जनप्रतिभटं कमनीयकान्त्या का कान्त्या कन्दर्पतन्त्रकलया कलितानुभावम् काञ्ची विहाररसिके कलुषातिचोरम् कल्लोलयस्वमयिते करुणाकटाक्षम् क्रान्तेन मन मन्मथमथेन विमोह्यमानस्वान्तेन सूतततरुमूलगतस्य पुंसाः कान्तेन किञ्चिदवलोकयलोचनस्य प्रान्तेन मां जननी काञ्चीपुरी विभूषे कामाक्षिकेऽपि सुजना स्वदपाङ्गसङ्गे कण्ठेन कन्दितकाळिमसम्प्रदायाः उत्तम सकल्पितचकोरकुटुम्बपोषा नक्तं दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षी कर्म जलधे कलसीसुतेन पासत्रया द्वयमी परिमोचनीया अत्यन्तचञ्चलमकृत्रिममञ्जनं किम् झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु कामाक्षी नित्यरुचिनीलिमकन्दलीते कामाक्षी नित्यमयमञ्जलिरक्स्तु मुक्तिबीजाय विभ्रममदोदयघूर्णिताय कन्दर्पदर्प पुनरुद्भवसिद्धिदाय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरोमकरकेतन विभ्रमाणाम् निन्दाङ्कुरो वितरलितोत्पलचातुरीणाम् दीपाङ्कुरो मिश्रकदम्बकानां कामाक्षी पालयतु माम् त्वदपाङ्गपातः कैवल्यदिव्यमणिरोहणपर्वतेभ्यः कारुण्यनिर्झरपयः कृतमज्जनेभ्यः कामाक्षी किङ्करितशङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः अल्पीय एव नवमुत्पलमं बहीना मीनस्य वासरणिरम्बुरहां च किं वा दूरे मृगी तदसमञ्जसमञ्जनञ्च कामाक्षी वीक्षणरुचौ तव तर्कयामः मिश्रीभवद्गरलपङ्किलशङ्करोर सीमाङ्गणे किमपि रिङ्खणमादधानः हेलावधूतललितश्रवणोद्बलोऽसौ कामाक्षी बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नव सुताटवीषुबुधकोकिललायमानं माध्वीरसं परिमलं च निरर्गलन्ते कामाक्षी वीक्षणा विलासवसन्तलक्ष्मी कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गी हा, हा, हा। देवी करुणा कामाक्षी किं तव कटाक्षमहामुवाहः जागर्ति देवि करुणासुखसुन्दरी ते ताटङ्करत्नरुचिदाडिमखण्डसोणी कामाक्षी निर्भरकटाक्षमरीचिपुञ्जा माहेन्द्रनीलमणिपञ्जरमध्यभागे कामाक्षी सत्कुवल्यस्य सगोत्रभावा दाक्रामतिश्रुतिमसौ तव दृष्टिपातः किञ्च स्फुटं कुटिलताम् प्रकटीकरोति ब्रूवल्लरीपरिचितस्य फलम् किमेतत् एषा तवाक्षि सुषमा विषमायुधस्य नारा शङ्के करोसि स तदा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शशिरां सुमौळेः बाणेन पुष्पधनुषः परिकल्प्यमाना त्राणेन भक्तमन्नसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटी शोषेण शोषय शिवे मम शोकसिन्धुं मारद्रुहामुकुटसीमनिलायमाने मन्दाकिनी पैसिते कुटिलं चरिष्णुः कामाक्षी कोपरभसाद्वलमानमीना सन्देहममुकुरयति क्षणमक्षिपातः कामाक्षी संवलितमौक्तिककुण्डलां चञ्चस्फतश्रवणचामर चातुरीकः स्तम्भे निरन्तरमपाङ्गमये भवत्या बद्धश्च कास्ति मकरध्वजमत्तःस्ति यावत्कटाक्षरजनी समयागमस्ते कामाक्षी तावदचिरान्नमता नराणाम् आविद्भवति अमृत दीदिति बिम्बचुम्बी संविन्मयं हृदयपूर्व गिरीन्द्रशृङ्गे कामाक्षी कल्पविटपीव भवत्कटाक्षो दित्सु समस्तविभवं न नराणां भृङ्गस्य नीलनलिनस्य च कान्तिसम्पात् सर्वस्वमेव हरतीति परं विचित्रम् अत्यन्तशीतलमनर्गलकर्मपाका काकोलहारि सुलभम् सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किन्तु कामाक्षी नीलमिदमित्ययमेव भेदः अज्ञातभक्तिरसमप्रसरविवेकम् अत्यन्तगर्वमनधीत समस्तशास्त्रम् अप्राप्तसत्यमसमीपगतं च मुक्तेः कामाक्षी मामवतु ते करुणा कटाक्षः पातेन लोचनरुचेस्तव कामकोटी पोतेन भयातुराणाम् पूतेन तेन नव काञ्चनकुण्डलां सुवीतेन शीतलया भूधरकन्यके मा पातेन लोचनरुचेस्तव कामकोटी पोतेन पातकपयोधिभयातुराणां का पूतेन तेन नवकाञ्चनकुण्डलां सुवीतेन शीतलया भूधरकन्यके मा